तत्कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च प्रियः अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च प्रियः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्त संकल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव कर्म कारणमुच्यते क्रियातेषु न कर्मसु अनुसर्यते सर्वसंकल्प सन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव निपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्सोऽध्यात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु सदा मानावमानयोः ज्ञानविज्ञानदृक्तात्मा कूटस्थो विदेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः सुहृन्मित्रा उदासीना मध्यस्य द्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा विलासीरपरिग्रहः योगेशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युचितं नातिनीचं चेलादिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचिन्तेन्द्रियक्रियः पूर्वविश्वासने युञ्जात् योगमात्मविशुद्धये शमं कायशिरोग्रीवं कारयन्न च स्थिरः सम्प्रेक्ष्य नासिकाग्रश्वं सशस्त्रानलोकयन् प्रसन्नात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनस्संयम्यमच्चित्तो युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नाद्यस्ततस्तु योगोऽस्ति न चैकान्तमनस्नतः न चास्वापचशीलस्य जाग्रतो नैव चार्जुनां युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः युक्त इत्युच्यते तदा यदा दीपो निवातस्थो नेकते सोमस्मृत योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यतो कर्मणे दिष्टं विरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति स्वमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र चैवायं सिद्धश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणात्युच्चाल्यते तं विद्या दुःखसंयोगं वियोगं योगसंहितं न निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः सदैर्जनैः परमे बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा नकिञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमेन आत्मन्येव वसन्नयेत् प्रशान्तमनसंयेनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येव तत्त्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं जन्मनः कृष्ण प्रमादिपरमदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं भगवानुवाच असंशयं महाबाहो मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च पूज्यते असंशयात्मनः योगो दृष्ट्वा परिमे मतिः तस्यात्मना तेजो वाक्सोपायनः अर्जुनोवाच
प्रदिष्टो महाबाहो विमूढो ब्रह्मणस्पति एतन्मे संशयं कृष्ण वदन्यं संशयस्यास्य एतानं सुवर्त्यते भगवानुवाच पातालयेषु नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत्सु दुर्गतं तात गच्छति पुण्यकृतां लोकान् जित्वा शाश्वती समाः शुचीनां श्रीमतां येहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति श्रीमताम् एतद्विदुर्लभतरं लोके तत्रतं बुद्धिसंयोगं नरदेवं वदेरिकं निरतेन ततो भूयः